लीलावते नाम्न्याः क्षेमास्थैर्या विजया ऐरारोग्या धनकनक वस्तुवाहनासिद्रस्तोः आदिभौतिका आदिदैविका आध्यात्मिक त्रिवृत्तापत्रियनिवारणपूर्वकाः मनदेवता इष्टदेवता कुलदेवताः सार्ववितरदेवता यस्वाहा अग्नये स्वाहा अग्नये नमः। अथवा पत्रमावृत्तनामदेश्याः नागेन्द्रनामदेश्याः जन्मनक्षत्रावशादो नामनक्षत्रावशादोः इह जन्मनि जन्मान्तरे सर्वदोष निवारणार्थं महामृत्युञ्जय स्वामी देवता कमलाकरसमेताः वनदेवता इष्टदेवता कुलदेवता वीरेश्वर स्वामी समेताः लक्ष्मी धनकनक वस्तु वाहनादि माता मन्त्रा प्रेरप्रसादादेः सर्वदोष निवारणार्थं सर्वयशश्च निवारणार्थं महामृत्युञ्जय स्वामी देवता समेताः महालक्ष्मी कृपाकटाक्ष सदाकाल सिद्धिरस्तोः महालक्ष्मी देवता स्वाहा महालक्ष्मी देवता नमः। अतः यजमानिः धनलक्ष्मीनाम्न्याः क्षेमास्थैर्यधैर्यविजयाैरारोग्यधनकनक वस्तुवासिद्धिरस्तोः आदिभौतिकादिदैविका आध्यात्मिक त्रिविध तापत्रिनिवारणपूर्वकाः अतः जगन्माता पितृदेवताभ्यो नमः। पार्वती परमेश्वर देवता स्वाहा पार्वती परमेश्वर देवताय नमः। अतः द्वितीया वृत्तस्य सतीशनामदेश्याः क्षेमास्थैर्या धैर्या विजया ऐरारोग्यधनकनक वस्तुवासिद्धिरस्तोः आदिभौतिका आदिदैविका आध्यात्मिक त्रिविध तापत्रयानि।